तृतीय स्कंदः अतैकोनविंशोऽध्यायः 19th chapter from sloka 1. मैत्रेय उवाच अवधार्य विरिञ्चस्य निर्व्यलीकामृतं वचः प्रहस्य प्रेम गर्भेन तदपाङ्गेन सोऽग्रहीत ततः सपत्तं मुखतः चरन्तं मकुतो भयम् अघानोत्पत्य गदया अनौ असुरमक्षजः ताहता तेन गदया निहता भगवत्करात् विगूर्णिता पतत् रेजे तदाद्भुतमिवाभवत् तदा लब्धतीर्थोऽपि न बबाधे निरायुधम् मानयन् समृद्धे धर्मम् विश्वक्सेनं प्रकोपयन् गदायाम् अपविद्धायाम् आहाकारे विनिर्गते आनयामास तद्धर्मम् सुनाभं च स्मरद्विभुः
व्यग्रचक्रं दिति पुत्राधनेन स्वपार्षदमुख्येन विसर्जमानम् चित्रावाचो तद्विदां खेचराणाम् तत्रास्मासन् स्वस्ति ते मुञ्जहीति सतं निशाम्यत्तरथङ्गमग्रतः व्यवस्थितं पद्मपलाशलोचनम् विलोक्य चामर्ष परिप्लुतेन्द्रियः वृषास्वदन्तच्छदमादशश्वसन् करालदंष्ट्रः चक्षुर्भ्याम् संचक्षाणो दहन्निव अभिप्लुत्य स्वगदया हतोऽसीत्याह नद्धरिम् पदासव्येन गां साधो भगवान् यज्ञसूकरः लीलया विशतः शत्रोः प्राहरद्वातरं हसम्
वाचायुधमाधत्स्व घटस्वत्वं जिगीषसि इत्युक्तः स तथा भूयः ताडयन् व्यनदद्भृशम् तां स आपततीं वीक्ष्य भगवान् समवस्थितः जग्राह लीलया प्राप्ताम् गरुत्मानिव स्वपौरुषे प्रतिहते हतमानो महासुरः नैच्छद्गदां दीयमानाम् हरिणा विगत प्रभः जग्राह त्रिशिखं शूलम् ज्वल ज्वलनलोलुपम् यज्ञाय धृतरूपाय विप्रायाभिचरन्यथा तदोजसा दैत्यमहाभटार्पितम् चकासदन्तक्त उदीर्णदीधिते चक्रेण चिच्छेद निशातनेमिना हरिर्यथाक्षपतत्रमुज्झितम्
बहुधारिणा हरेः प्रत्येत्य विस्तीर्णमुरो विभूतिमत् प्रवृद्धरोषस्य कठोरमुष्टिना नदन् प्रहृत्योऽन्तरधीयतासुरः श्री हरये नमः। प्रेमिकेन्द्र सुखनाथ महाराज